गुरुश शुक्लः शरीराहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। गौरी पद्मावती मेधा सावित्री विजयार्या देवसेना बुधा स्वाहा मातरो लोकमातरः प्रतिपुष्टिरुधानुष्टियात्मनः कुलदेवता गणेशेनादिका हेतो मृत्यो पूजाश्च षोडश पंचात्मदेवताभ्यो नमः अनन्तकोटि नमस्कारान् समर्पयामि। हस्ते जलमादाय अनेकटेन पूजाश्रेण श्री गणपति गौरी वरुण नवग्रह मंडल पूर्णस्मात्रिकानां पूजनं प्रियन्तान् नमः। सत्यासन्दमे यजमानस्य कल्याणकामाः यानि कानि च पापानि जन्मान्तर्गतानि च तानि सर्वाणि नश्यन्तु। प्रदक्षिणायां